ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरुच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य 33 पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। तत्र सर्वादौ तावत् अस्माभिः उभयशब्दविषये विचारः कृतः। विगतपाठे यः विचारः आरब्धः तस्य सम्पन्नता कृता। नाम तत्र उभय इत्यस्य शब्दस्य नित्यतया एव सर्वनामसंज्ञा भवति सर्वादीनि सर्वनामानि इत्यनेन। तत्र प्रथमचरमतया अल्पार्धकतिपयनेमाश्च इत्यनेन तु परेणापि शास्त्रेण अत्र तयप् प्रत्ययान्ततया, नाम तयपः अयजादेशः भवति अतः स्थानिवद्भावेन तयप् प्रत्ययान्ततया प्रकृते अत्र जसि परतः विकल्पेन सर्वनामसंज्ञा न भवति, अपि तु नित्या एव सर्वनामसंज्ञा भवति सर्वादीनि सर्वनामानि इत्यस्य सूत्रस्य अन्तरङ्गत्वात्। ततः अस्माभिः परिभाषा पठिता प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति। एषा परिभाषा डतरडतम इत्यनयोः द्वयोः प्रत्यययोः ग्रहणविषये अत्र प्रवृत्ता। ततश्च तत्र अस्याः परिभाषायाः अपवादपरिभाषा निषेधपरिभाषा अपि अस्माभिः दृष्टा। तत्र डतरडतम अनयोः प्रयोगः क्वापि न भवति इति कृत्वा, नाम केवलयोः प्रत्यययोः प्रयोगः क्वापि न भवति इति कृत्वा तत्र प्रत्ययग्रहणे तदन्ताः ग्राह्याः इत्यनया परिभाषया डतमजन्तानां डतरजन्तानां प्रत्ययानां शब्दानां सर्वनामसंज्ञार्थम् अनयोः अत्र पाठः कृतः डतरडतमयोः इति ज्ञातं। परन्तु संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति या परिभाषा कुमारी गौरितरा इत्यादिषु प्रयोगेषु उपयुक्ता भवति सा अत्र प्राप्यमाणा भवति। यदि तस्याः अत्रापि प्रवृत्तिः स्यात् तर्हि तु तत्र तन्नाम सर्वनामसंज्ञा डतरजन्तानाम् अपि च डतमजन्तानां प्रत्ययानां न स्यात्। कुतः? संज्ञाविधिः एषः अतः। परन्तु तत्र सिद्धान्तः अस्माभिः ज्ञातः यत् यदि तदन्तानाम् अत्र संज्ञा न स्यात् तर्हि केवलयोः अनयोः प्रत्यययोः गणे पाठवैयर्थ्यं स्यात्। नाम केवलयोः अनयोः सर्वनामसंज्ञायाः प्रयोजनमेव न स्यात्। यतः प्रत्यययोः तु प्रयोगः न भवति, प्रयोगस्तु प्रत्ययान्तस्य एव सर्वदापि भवति। न केवला प्रकृतिः प्रयोक्तव्या न वा प्रत्ययः इति नियमानुसारेण। अतः अनयोः पाठः अत्र व्यर्थः स्यात्। व्यर्थः सन् ज्ञापयति यत् प्रकृते संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषा न प्रवर्तते, इति निषेधः न प्रवर्तते। प्रकृते प्रत्ययग्रहणे तदन्तग्रहणं भवत्येव। अपि च तत्र
संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषायाः ज्ञापकं सुप्तिङन्तं पदम् इति सूत्रं भवति। तस्मिन्नपि सूत्रे अन्तग्रहणं यत् कृतं वर्तते तद् इह ज्ञापकं भवति। तदपि अस्माभिः तत्र विस्तरेण चिन्तितं, तत्र ज्ञापकमपि दृष्टम्। ततः च अस्माभिः डतर डतम एतदनन्तरं तत्र गणे नाम सर्वादिगणे अन्येति शब्दः यः पठितः तस्य सर्वनामसंज्ञा भवति। तत्र विशेषः यः कोऽपि नास्ति इति कृत्वा तदनन्तरं विद्यमानः यः शब्दः अन्यतर इति शब्दः तद्विषये विचारः कश्चन आरब्धः गतपाठे। तत्र व्याख्यात्रा च उक्तं गतपाठस्य अन्ते व्याख्यातुः पङ्क्तयः इत्थम् अस्माभिः दृष्टाः। ननु डतरग्रहणेन एव सिद्धे सर्वादिगणे अन्यतरशब्दपाठः व्यर्थः। अन्यतमशब्दस्यापि डतमप्रत्ययान्तत्वात् सर्वनामत्वापत्तेः इत्यत आह। नाम तत्र अस्माभिः अन्यतर अन्यतम इत्यनयोः द्वयोः शब्दयोः विचारः आरब्धः वर्तते। तत्रापि वयं सर्वादिगणं यदा पश्यामः तत्र अन्यतर इत्येक एव शब्दः तत्र गणे वर्तते। अन्यतम इति शब्दस्तु गणे नास्ति। तथापि तत्र शब्दद्वयस्य विषये अपि विप्रतिपत्तिद्वयं प्रकट्यते। नाम पूर्वपक्षद्वयम् अथवा आशङ्काद्वयम् अत्र ग्रन्थकारेण उपस्थाप्यते। तत्र अन्यतरशब्दविषये आशङ्का का नाम अस्य अन्यतरशब्दस्य अन्ते अपि डतर इति खलु प्रत्ययः श्रूयते। अतः तस्य श्रवणेन डतरप्रत्ययान्तत्वादेव अन्यतरशब्दस्य सर्वनामसंज्ञा सिद्धा भवति। तर्हि अन्यतरशब्दः पृथक्तया अस्मिन् गणे कुतः पठनीयः इत्येकम्। अपि च अन्यतमशब्दः अपि डतमजन्तः नाम डतमम् इति प्रत्ययः तस्य अन्ते स्यात् इति दृष्ट्वा रूपं ज्ञायते। यतः अन्ये अन्ते तम इति श्रूयते यथा कतम इत्यत्र श्रूयते। अतः अस्यापि सर्वनामसंज्ञा स्यात्, परन्तु अन्यतमशब्दस्य सर्वनामसंज्ञा न भवति। तर्हि कथम् अनयोः उभयोः विप्रतिपत्त्योः अग्रे निरासः कर्तव्यः वर्तते तत्तु अस्माभिः पठनीयं वर्तते। गते पाठे एतावान् पक्षः एतत् शब्दद्वयविषये अस्माभिः उपस्थापितः आसीत्। तत् मनसि कृत्य वयम् इदानीम् अग्रिमे पाठे प्रविशामः। एवञ्च षड्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र 34 पाठः एषः आरब्धः भवति। तत्र 34 पाठे अस्मिन् वयं तदेव व्याख्यातुः क्रमम् आश्रित्य एव अग्रे गच्छामः। किं कथयति सः अग्रे पश्यन्तु। नाम पूर्वपक्षं नाम विप्रतिपत्तिपरां पङ्क्तिम् उपस्थाप्य या च अस्माभिः अधुनैव पुनरपि स्मृता। ततः कथयति नाम इत्यत आह किमाह पश्यन्तु मूले व्याख्यायाम् अन्यतरान्यतमशब्दौ अव्युत्पन्नौ इति मूले पश्यन्तु पङ्क्तिम्। अन्यतर अन्यतमशब्दौ अव्युत्पन्नौ स्वभावात् द्विबहुविषये निर्धारणे वर्तेते इत्युच्यते। अस्याः सर्वस्याः पङ्क्तेः अस्माभिः इदानीं व्याख्यानं कर्तव्यं वर्तते। तत्र पङ्क्तेः आदौ सामान्यम् अर्थम् अहं कथयामि, ततः व्याख्याप्रवेशः भविष्यति। कथयति अन्यतर इति शब्दः यस्य श्रवणेन एवं ज्ञायमानम् अस्ति यत् अस्य अन्ते तार इति स्यात्। नाम तर इति श्रूयते, अतः तरप् इति प्रत्ययः अस्य क्षन्तव्यः डतर इति प्रत्ययः अस्य अन्ते स्यात् इति
दृष्ट्वा रूपं दृष्ट्वा ज्ञायमानम् अस्ति एवं खलु। तर्हि एवमेव अन्यतमेति शब्दमपि दृष्ट्वा अस्य अन्ते डतम स्यात् इति दृष्ट्वा ज्ञायमानम् अस्ति, परन्तु तथा नास्ति एव। तत्र डतरच् नाम अन्यतर इत्यस्य अन्ते नाम इति शब्दे न तु डतर प्रत्ययः अस्ति। डतर अर्थात् डतरच्, तस्यापि चकारस्य इतिसंज्ञा भवति, डकारस्यापि वस्तुतः इतिसंज्ञा भवति, अतर इत्येव अवशिष्यते। तच्च अस्माभिः पूर्वं श्रुतं वर्तते। समीचीनं। तथा भाति श्रुत्वा दृष्ट्वा, परन्तु अत्र डतर प्रत्ययः नास्ति। अपि च डतमच् इति यः प्रत्ययः, सः प्रत्ययः अन्यतम इत्यत्र नास्ति। श्रुत्वा भासते ओह तम डतम इत्यस्य अतम इति अन्ते अथवा तम इति अन्ते श्रूयमाणं वर्तते, अतः कदाचित् प्रकृते डतमच् इति प्रत्ययः स्यात्, परन्तु तथा नास्ति। मूले उच्यते अव्युत्पन्नौ, नाम एतौ शब्दौ अव्युत्पन्नौ स्तः। अग्रे उच्यते स्वाभावात् द्विबहु विषये निर्धारणे वर्तेते। नाम स्वस्य स्वभावात्, नाम एतेषां स्वभावः नाम एतेषां या प्रकृतिः एतेषां, नाम यथा लोके यस्मिन् अर्थे एतौ स्वाभाविकतया उपयुज्यमानौ वर्तेते। सः अर्थः कः नाम द्वयोः मध्ये यदा कस्यचित् एकस्य निर्धारणं कर्तव्यं भवति तदा अन्यतर इति शब्दः प्रयुज्यते वाङ्मये। एवमेव यदा बहुषु कस्यचित् निर्धारणं कर्तव्यं भवति तदा अन्यतम इति शब्दः प्रयुज्यते। अतः निर्धारणे नाम तादृशनिर्धारण क्रमशः द्वयोः बहुषु च तत्र निर्धारणार्थे, नाम कस्यचित् पदार्थस्य अथवा कस्यचित् विषयस्य निर्धारणं यदि कर्तव्यं भवति तदा एतौ शब्दौ तत्र प्रयुज्येते, नाम तादृश अर्थे अनयोः प्रयोगः भवति इत्युच्यते। एवं खलु। तर्हि एवं रीत्या उक्तं, परन्तु तत्र अग्रे किम् अस्ति कथयन् व्याख्याता इति चेत् तत् पश्यन्तु, तत्र अवधानं कुर्वन्तु। इति तु सामान्येन पङ्क्तेः समन्वयनं कृतं। पश्यन्तु, डित्थादिशब्दवत् प्रकृतिप्रत्ययविभागविहीनौ इत्यर्थः। नाम यथा डित्थशब्दः उच्यते, तत्र प्रकृतिः वा प्रत्ययः वा खलु। बालानां क्रीडनकं भवति खलु, गजः वा अथवा मृगः वा, तस्य कृते उच्यते डित्थ इति, डित्थशब्दः। तत्र प्रकृतिप्रत्ययविभागः न क्रियते। सः शब्दः परम्परया रूढ्या वा यथा लब्धः तथैव स्वीक्रियते। अव्युत्पन्नत्वं च तस्य स्वीक्रियते। शब्दानां विषये अपि इदं पक्षद्वयं वर्तते। प्रातिपदिकानि व्युत्पाद्यन्ते, प्रातिपदिकानि नापि व्युत्पाद्यन्ते। तर्हि प्रकृतिप्रत्ययविभागहीनौ, नाम अत्र या कापि प्रकृतिः नास्ति, यः कोऽपि प्रत्ययः नास्ति। अन्यतम इति शब्दौ अपि तादृशौ एव। अत्र या कापि प्रकृतिः न स्वीक्रियते, यः कोऽपि प्रत्ययः न कल्प्यते, साक्षात् अनयोः स्वीकारः अव्युत्पन्नतया स्वीक्रियते, तावदेव। कथयति अग्रे, किं यत्तदेकेभ्यः एव, किं यत्, पश्यन्तु अत्र के शब्दाः सन्ति, किं यद् तद् एक, एतेभ्यः एव डतरडतमविधानादिति भावः। कुतः नाम कुतः अव्युत्पन्नत्वम् एतयोः शब्दयोः अत्र गृह्यमाणं वर्तते इति चेत्, तत्र
डतरच प्रत्ययः डतमच प्रत्ययः अर्थात् डतरप्रत्ययः डतमप्रत्ययः च एतेभ्यः शब्देभ्यः एव सूत्रकारेण विहितः वर्तते। केभ्यः? किं, यद्, तद्, एक। सम्यक्। किम् एतस्मात् यदि उभयोः विधानं क्रियेत तर्हि कतरः कतमः इति रूपं भवति। यद् इत्यस्मात् कुर्मः यदि यतरः यतमः इति रूपद्वयं भवति। तद् इत्यस्मात् यदि कुर्मः तर्हि ततरः ततमः इति रूपं भवति। एक इत्यस्मात् यदि कुर्मः तर्हि एकतरः एकतमः इत्येवं रूपाणि भवन्ति सर्वेषु लिङ्गेषु सर्वेषु च वचनेषु। इतः बहिः डतरजन्ताः डतमजन्ताः प्रयोगः एव न सन्ति इति अयं विषयः अस्माभिः तद्धितेषु अपि विस्तरेण पठिष्यते। तर्हि अन्यतर अन्यतम इत्यत्र कथम् उभयत्र अन्यशब्दः श्रूयते। तस्मात् तु डतरच् डतमच् वा न विहितः। यथा अन्यशब्दः किं यत् तद् एक इति अस्मिन् परिगणने सः शब्दः न दृश्यते। अतः सुतरां वयं अन्यतर इति शब्दं अन्यतम इति च शब्दं डतरप्रत्ययान्तं डतमप्रत्ययान्तं वा डतमप्रत्ययान्तं च वक्तुं नैव शक्नुमः इति। अतः एव अनयोः शब्दयोः तत्र अव्युत्पन्नप्रातिपदिकत्वं स्वीक्रियते। सम्यक्। तर्हि कथयति नन्वेवं सति नाम एतौ शब्दौ अव्युत्पन्नौ स्तः अङ्गीकुर्मः। एवं सति अन्यतर एवं सति अन्यतर अन्यशब्दाभ्याम् अत्र तमापि योजनीयः, क्षन्तव्यः। नाम टीका यदि भवतां टीकायां दोषः अस्ति तर्हि सम्यक् कुर्वन्तु, नास्ति चेत् सम्यक् अस्ति, चिन्ता नास्ति। कथमस्ति पङ्क्ति? एवं च अन्यतम एवं सति अन्यतरान्यशब्द अन्यतरान्य इति अस्ति खलु, तत्र अपरः यः अन्य इति अस्ति तस्मादनन्तरं तम इति योजयन्तु। अत्र लेखनस्य कश्चन दोषः जातः वर्तते, लेखनाभावः जातः वर्तते। तर्हि कथं पठनीयम् एतत्? एवं सति अन्यतर अन्यतमशब्दाभ्यां, यतः अस्माभिः अन्यतर अन्य इति शब्दवाच आदाय विचारः नारब्धः वर्तते, अस्माभिः तु अन्यतर अन्यतम इति शब्दद्वयमादाय विचारः तत्र आरब्धः वर्तते। सम्यक्। तदेव अग्रे कथयन्नस्ति। किं कथयति? नन्वेवं सति, पुनः पठामि। नन्वेवं सति अन्यतर अन्यतमशब्दाभ्यां द्विबहुनिर्धारणावगमः कथम् इत्यत आह। यतः तत्र द्वयोरेकस्य निर्धारणे डतरच् इति उच्यते। वा बहूनां जातिपरिप्रश्ने डतमच् इत्युच्यते। एकाच्च प्राचाम् इत्युच्यते। तस्य अर्थं नाम डतरच् प्रत्ययविधायकस्य सूत्रस्य अर्थं यदि पश्यामः तर्हि द्वयोः मध्ये एकस्य कस्यचित् निर्धारणं यदि कर्तव्यं भवति तर्हि डतरच् इति प्रत्ययः भवति। बहुषु यदि कस्यचित् एकस्य निर्धारणं कर्तव्यं भवति तर्हि डतमच् इति प्रत्ययः भवति। समीचीनम्। तर्हि तादृशावस्थायां तत् सत्यं। तादृशः अर्थः यदि अस्ति तर्हि वयं लोके पश्यामः अन्यतरशब्दस्य अपि प्रयोगः द्वयोः मध्ये एकस्य निर्धारणाय भवति। अन्यतम इति शब्दस्य प्रयोगः बहुषु कस्यचित् अथवा केषाञ्चित् निर्धारणाय भवति, वा न वा? तर्हि यदा एतेभ्यः नाम उभयोः अनयोः शब्दयोः डतरच् अपि च डतमच् इति प्रत्ययौ एव न स्तः इति भवता उच्यते, एतौ अव्युत्पन्नौ स्तः इति उच्यते, तर्हि कथं वा एताभ्याम् उभाभ्यां शब्दाभ्यां डतरजर्थः डतमजर्थः च
प्रकट्यते अथवा डतरजर्थे डतमजर्थे एतत् शब्दद्वयं कथं वा प्रयुज्यते इति अत्र पूर्वपक्षस्य अभिप्रायः। कस्य? नन्वेवं सति मूले व्याख्यां पश्यन्तु। नन्वेवं सति अन्यतमशब्दाभ्यां द्विबहुनिर्धारणावगमः कथम्? तस्य उत्तरं तत्र एतद् मूले दत्तम् अस्ति। स्वभावादिति। मूले पङ्क्तिं पश्यन्तु। स्वभावात् द्विबहुत्वे निर्धारणे वर्तेते। नाम एतौ शब्दौ तदेव द्विबहुविषये, द्विबहुत्वेति न, द्विबहुविषये नाम द्वयोः निर्धारणं यदि कर्तव्यं भवति, बहुषु च निर्धारणं यदा कर्तव्यं भवति, तादृशे अर्थे स्वभावात् एतयोः प्रयोगः भवति इति। स्वभावः नाम प्रकृत्या, सा च प्रकृतिः तेषां शब्दानां लोकात् ज्ञाता भवति। संस्कृतलोकात् वैदिकात् च लोकात्, तत्र तयोः एव अर्थयोः तौ शब्दौ व्यवह्रियेते, अतः तद्वद् तेषाम् अर्थः अपि अस्माभिः लोकादेव गृह्यते इत्यर्थः। अग्रे कथयति, एवञ्च अन्यतमशब्दस्य न सर्वनामत्वम् इत्यतः आह। अस्तु अस्तु अस्तु, तर्हि एतावता किं जातम्? एतावता अन्यतरशब्दविषये तु स्पष्टता जाता। अन्यतरशब्दः गणेन पठितः, क्षन्तव्यः, गणे पठितः, परन्तु सः डतरप्रत्ययग्रहणेन एव सः सिद्धः भवति इति यः पूर्वपक्षः, सः इदानीं निरस्तः, तस्य निरासः जातः। नाम तथा नास्ति। कुतः? यतः अन्यतरशब्दे डतरप्रत्यय एव सूत्रकारेण न विहितः वर्तते, अतः तस्य सर्वनामसंज्ञा यदि अपेक्षिता, अन्यतरस्मिन्, अन्यतरस्मै, अन्यतरेषाम् इत्यादीनां यदि रूपाणि अपेक्षितानि, तर्हि तस्य सर्वनामसंज्ञार्थं गणे पाठः कर्तव्यः। यतः सर्वनामसंज्ञायाः परमेव सर्वनामसंज्ञाकार्याणां प्रवृत्तिः भवितुम् अर्हति, नान्यथा। समीचीनम्। अन्यतरशब्दविषये तु स्पष्टता जाता। इदानीम् अग्रे उच्यते, एवञ्च, व्याख्यातारं पश्यन्तु, एवञ्च अन्यतमशब्दस्य न सर्वनामत्वम् इति इत्यतः आह। नाम तर्हि तु अन्यतमशब्दस्य सर्वनामसंज्ञा न भवति, सत्यं न भवति, अतः एव कथयति किं तत्र इति। मूले पश्यन्तु, तत्र अन्यतमशब्दस्य गणे पाठाभावान्न संज्ञा इति। नाम अन्यतमशब्दः तु गणे न पठितः, न च सः डतमच प्रत्ययान्तः। कुतः? अव्युत्पन्नत्वं तस्य वर्तते, एवं खलु। तस्मात् नाम अन्यशब्दात् डतमच् प्रत्ययस्तु न विहितः, सः तु किं यत्तदेकेभ्य एव विहितः वर्तते, यथा डतरच् विहितः तेभ्य एव। अतः गणे अन्यतमशब्दः न पठितः इति कृत्वा तस्य सर्वनामसंज्ञा न भवत्येव इत्यर्थः। तत्र इत्यस्य अर्थं कथयन् अस्ति व्याख्याता, एतयोः मध्ये इत्यर्थः। नाम अन्यतम इति शब्दयोः मध्ये अन्यतमशब्दः यः वर्तते, तस्य गणे पाठः नास्ति इति कृत्वा तस्य सर्वनामसंज्ञा अपि न भवति इति। एवं खलु। अग्रे कथयति, अन्यतरशब्दस्य तु डतरप्रत्ययान्तत्वाभावे अपि, नाम अन्यतरशब्दः यः वर्तते सः डतरप्रत्ययान्तः अथवा डतरच् प्रत्ययान्तः नास्ति, अभावे अपि सर्वादिगणपाठादेव सर्वनामत्वम् इत्युक्तप्रायम्। तर्हि नाम सर्वादिगणपाठः अन्यतरशब्दस्य वर्तते, अतः तस्य तु सर्वनामत्वं भवत्येव, नाम तस्य सर्वनामसंज्ञा तु भवत्येव इत्युक्तप्रायं। नाम अयं विषयः अत्र उक्तः भवति, नाम साक्षात् ज्ञातः भवति, साक्षात् कथितः भवति। कुतः? तस्य एव शब्दस्य गणे पाठः वर्तते, न तु अन्यतमशब्दस्य गणे पाठः वर्तते इति। तर्हि अनयोः द्वयोः अपि शब्दयोः विषये जागरूकतया भाव्यम्। अन्यतरस्मिन्, अन्यतरस्मै, अन्यतरस्मात्
इत्यादीनि रूपाणि एव भवन्ति। अन्यतमस्मिन् इत्यादीनि रूपाणि न भवन्ति। तत्र तु अन्यतमे रामवत् एव रूपाणि भविष्यन्ति। तस्य सर्वनामसंज्ञा नास्ति। अतः सर्वनामसंज्ञाम् आश्रित्य यानि कार्याणि प्रवर्तन्ते तानि कार्याण्यपि अत्र न भवन्ति इति ज्ञेयम्। समीचीनम् इति तत्र गणं वयं पश्यामः। नाम यथा सर्वविषु इत्यतः आरभ्य अन्यतरशब्दविषये अपि विशेषः उक्तः अभूत्। तत्र तद् प्रसङ्गवशात् अन्यतमशब्दविषये अपि अत्र चर्चा जाता। अग्रे व्याख्याता किं कथयति? अथ त्व इत्येकप्रातिपदिकभ्रमं वारयन् अप्रसिद्धार्थत्वाद्व्याचष्टे इति। तत्र भवन्तः एकवारं गणमपि पश्यन्तः भवन्तु। अन्यतर इत्यस्मात् शब्दात् अपरः शब्दः कः अस्ति? तत्र इतर इति शब्दः वर्तते। एवं खलु? इतर इति यः शब्दः वर्तते अन्यवाचकः, तस्यापि सर्वनामसंज्ञा भवति। अतः तदेव इतरस्मिन् अपि च तत्र इतरस्मै, इतरस्मात् इत्यादीनि रूपाणि भवन्ति। अस्मिन् शब्दे अपि डतरच प्रत्ययः अस्ति इति न भ्रमितव्यम्। सम्यक् अस्यापि शब्दस्य प्रकारान्तरेण सिद्धिः भवति। तत्र इना तरति इति व्युत्पत्तिः कोशेषु दृश्यते। ई धातोः तृच् नाम इति शब्दात् इना तरति इति इति उपपदत्वात् तृप्लवनसन्तरणयोः अच प्रत्यये सति तस्य सिद्धिः प्रदर्श्यते विद्वद्भिः। अपि च अथवा तत्र एवमपि उच्यते इतेन इतः इति शब्दः वर्तते। तस्य अर्थः भवति ज्ञानम्। इतेन क्षीयते इति बाहुल्कात् अर इति प्रत्ययं कृत्वा अपि इतर इति शब्दस्य सिद्धिं प्रकटयन्ति केचन। अन्यः, नीचः, अवरः इत्यादीन् अर्थान् अपि अस्य शब्दस्य कथयन्ति केचन। परन्तु अत्रापि तदेव अन्यतर इति शब्दवत् इतर इत्यत्रापि अन्ते तर इति शब्दः श्रूयते। अतः अत्रापि डतर प्रत्ययः स्यात् इति न भ्रमितव्यं। यतः अत्र डतर च प्रत्ययः नास्ति, स्वतन्त्र एव अयं शब्दः अस्य। अतः अस्य सर्वनामसंज्ञा भवति। अग्रे पश्यन्तु। अग्रे शब्दद्वयं दृश्यते समानमेव। किं? त्व गणे। पूर्वमपि मम अपि एकवारं भ्रमः जातः आसीत् कथं वारद्वयं, परन्तु यदा स्मृतं पुनः पठितं नैव। त्व इत्येवमेव वर्तते। केचन अत्र एकं तकारान्तमपि अङ्गीकुर्वन्ति त्वत् इति। तद्विषये कथयन् अस्ति ग्रन्थकारः, मतान्तरमपि कथयन् वर्तते प्रकृते। अतः पुनः पश्यन्तु व्याख्याता किं कथयति। अथ त्व इत्येकप्रातिपदिकभ्रमं वारयन्, नाम इदम् एकमेव प्रातिपदिकं नास्ति इति भ्रमं वारयन् अप्रसिद्धार्थत्वाद्व्याचष्टे इति। नाम अप्रसिद्धार्थत्वात् तस्य व्याख्यानं कुर्वन् वर्तते इति। नाम शब्दद्वयं समानमेव। त्व इत्येव अत्र समानता एव वर्तते, परन्तु अत्रत्यः यः विशेषः वर्तते सः तथा प्रसिद्धः नास्ति। अत्र भवन्तः सूक्ष्मतया यदि बुद्धिं कुर्वन्ति तदा एव ज्ञायते अनयोः द्वयोः शब्दयोः कः व्यत्यासः, कः भेदः इति। व्याचष्टे, किं व्याचष्टे इति चेत् कथयेत्। तत्र मूलं प्रति इङ्गितं करोति व्याख्याता। त्व इति द्वावपि अदन्तौ अन्यपर्यायौ इति मूले उक्तं खलु।
त्व त्व इति द्वौ अपि अदन्तौ स्तः नाम अकारान्तौ एतौ द्वौ अपि शब्दौ स्तः अन्यपर्यायौ। एवं खलु नाम अन्यशब्दस्य यः अर्थः वर्तते तस्मिन् एव अर्थे एतौ द्वौ शब्दौ अपि वर्तेते इत्यर्थः। एवं खलु तत्र अग्रे कथयति तत्र व्याख्याता किं कथयति आदौ तत् पश्यामः। अन्यशब्दसमानार्थकौ इत्यर्थः नाम अन्यशब्दस्य यः अर्थः स एव अर्थः अनयोः अपि भवति इति। एवं खलु अग्रे व्याख्याता कथयति द्वयोः अपि अदन्तत्वे अन्यतरपाठवैयर्थ्यं परिहरति। द्वयोः अपि तदन्तत्वे द्वयोः अपि अदन्तत्वे नाम द्वयोः अपि अदन्तत्वं वर्तते खलु तर्हि तु उभयोः समानत्वं वर्तते तर्हि अन्यतरस्य पाठः कुतः व्यर्थः खलु। नाम द्वयोः एकस्य नाम द्वयोः अपरस्य नाम अन्यतरस्य कस्यचित् एकस्य तत्र पाठः व्यर्थः खलु एकः एव पठनीयः त्व इति शब्दः। तर्हि तत्र उच्यते तथा नास्ति भोः अनयोः द्वयोः शब्दयोः वैयर्थ्यं नास्ति द्वयोः अपि प्रयोजनम् अस्ति द्वयोः मध्ये च कश्चन भेदोऽपि अस्ति इति चेत् उच्यते। एक इति मूले पश्यन्तु एकः उदात्तः अपरः अनुदात्तः कदाचित् शब्देषु स्वरगतः अपि भेदः भवति सम्यक् स च स्वरः साक्षात् न दृश्यते स तु उच्चारणविषयः उदात्तः अनुदात्तश्च कदाचित् लेखनपरिपाट्यां दृश्यते अपि वेदेषु दृश्यते वेदेषु स्वरचिह्नानि दृष्ट्वा वयं जानीमः अयम् उदात्तः अयम् अनुदात्तः अयं स्वरितो वा एवं रीत्या स एव भेदः प्रकृते वर्तते। एकः शब्दः त्व इति उदात्तः अपरश्च त्व इति अनुदात्तः वर्तते अयम् अत्र भेदः वर्तते। द्वयोरपि उदात्तानुदात्तयोः एतयोः सर्वनामसंज्ञा अपेक्षिता इति कृत्वा उभयोरपि अत्र पाठः कृतः सूत्रकारेण एवं कणकारोऽपि स एव सूत्रकारः एव नाम सर्वादिगणे अत एव अनयोः द्वयोः पाठः कृतः। अग्रे किं कथयति व्याख्याता इत्येक इति मूले पश्यन्तु इत्येके कथयति इति कतिपये वृत्तिकृतादयो मन्यन्ते इत्यर्थः। उक्तं खलु एकः उदात्तः अपरः अनुदात्तः इत्येके नाम एके नाम एकशब्दः अन्यार्थः अपि भवति यत्र अन्यार्थः भवति तत्र तस्य द्विवचनं बहुवचनम् अपि भवति। संख्यावाची तु नित्यम् एकवचनान्तः एव एकशब्दः भवति इति अचिरेण अग्रे अयं विचारः अपि आगमिष्यति। अस्तु तर्हि कथयति इति वृत्तिकृतादयः नाम काशिकाकारादयः तदनुयायिनः च तथा मन्यन्ते तेषाम् एवम् इदं मतं वर्तते। तत्र कथयति व्याख्याता एतं मन्ये इत्युदात्तत्वस्य उतत्वः पश्यन् इत्यादौ अनुदात्तस्य च ऋग्वेदे दर्शनादिति भावः। वृत्तिकारादीनामपि तत्र यद्मतं वर्तते तत् प्रबलम् अस्ति तैः वाङ्मयं दृष्ट्वा एव गणपाठे अकारान्ततया अनयोः शब्दयोः पाठः दृष्टः तस्य च रहस्यं ज्ञातम्। एवं खलु एतत्त्वं मन्ये इत्यस्मिन् प्रयोगे ऋग्वेदे त्वम् इत्यत्र उदात्तः श्रूयते त्वशब्दः तत्रैव ऋग्वेदे उतत्वः पश्यन् इत्यत्र त्वः इत्यत्र अनुदात्तश्रवणं वर्तते। उभयोरपि अनयोः सर्वनामसंज्ञा भवतु एतदर्थम् अत्र पाठः कृतः वर्तते इति अनयोः समानत्वम् अत्र मत्वा अन्यतरस्य पाठः व्यर्थः इति तु अस्माभिः न चिन्तनीयम् इति भावः। एवं खलु अग्रे किं कथयति व्याख्याता एकस्तान्त इति मूले पश्यन्तु
एकस्तान्तः इत्यपरे, नाम अनयोः एकः तकारान्तः वर्तते। नाम केचन अत्र प्रथमं त्व इति अकारान्तं चिन्तयन्ति, अपरः द्वितीयः यः वर्तते सः तकारान्तः वर्तते, अकारान्तः नास्ति इति केचन तथा मन्वते, अपरे जनाः तथा चिन्तयन्ति अथवा प्रतिपादयन्ति इति। तत्र कथयति व्याख्याता, संहितापाठे त्वद् इति छेदम् आश्रित्य प्रथमस्तकारान्तः द्वितीयः अदन्तः इत्यपरे मन्यन्ते इत्यर्थः। आमामां, ते द्वितीयं तकारान्तं न, प्रथमं तकारान्तं मन्यन्ते। नाम संहितापाठे, नाम यदा गणशब्दानां यदा संहितया पाठः क्रियते, कथं त्वत्तव, त्वत्त्वा, त्वत्त्वा, त्वत् त्वा इति, तत्र त्वद् इत्य नाम संहिता, नाम संहितया यदा पाठः सर्वादिगणस्य क्रियते तदा त्वद् इति छेदमाश्रित्य, तर्हि त्वद् इति पृथक्तया तद् त्वद् इति पृथक्तया कुर्वन्ति। त्वत् इति यः तकारान्तः शब्दः वर्तते, अत्र तु त्वद् इति जष्ट्वेन वदन्नस्ति कः व्याख्याता। वस्तुतः तेषां मते तकारान्तः सः, नाम पृथक्तया छेदं यदा कुर्वन्ति, संहिताच्छेदं यदा कुर्वन्ति, विच्छेदं कृत्वा यदा लिखन्ति गणपाठं, तथा त्वत् इति प्रथमं शब्दं तकारान्तं पठन्ति। तदेव कथयति, छेदमाश्रित्य प्रथमस्तकारान्तः, द्वितीयः अदन्तः, द्वितीयः यः त्वशब्दः सः तु अकारान्तः इत्यपरे मन्यन्ते इत्यर्थः इति अन्ये केचन विद्वांसः तत्र अङ्गीकुर्वन्ति, तथा प्रतिपादयन्ति इति अर्थः अस्याः पङ्क्तेः। कस्याः? एकस्तान्तः इत्यपरे। कथयति, अन्यथा एकश्रुत्या वा स्वरविनिर्मुक्तं वा सकृदेव पठेत्। नाम यदि एक एव शब्दः अत्र विवक्षितः स्यात् तर्हि एकश्रुत्या, नाम एकेन श्रवणेन एव स्वरविनिर्मुक्तं वा अथवा स्वरं विना वा सकृद् एव, नाम एकवारमेव पठेत्। कं शब्दं? त्व इति शब्दं। कथयति, तावता एव द्वयोरपि लाभात्, नाम सकृत् पठनेनापि द्वयोः अपि तत्र लाभः, नाम एकश्रुतिविधानं तत्र भवति। तद् वयम् अग्रे वैदिकप्रकरणे छन्दः प्रकरणे अथवा स्वरप्रकरणे ज्ञास्यामः। तर्हि किं तत्र उच्यते? तावता एव द्वयोरपि लाभात्, नाम एवं रीत्या, नाम एकश्रुत्या वा पठति स्म, अथवा स्वरविनिर्मुक्तं, नाम स्वरविहीनतया तत्र एकवारमेव एतं शब्दं पठति स्म। पश्यन्तु, तत्र स्वरसहितः गणपाठो वा सूत्रपाठो वा पूर्वं भवति स्म, एवं खलु? अधुना तेषां स्वराणां प्रयोगः नास्ति। अधुना व्याख्यानपरिपाट्या एव सर्वम् अवगम्यते, बुध्यते, बोधयन्ति च। यथा स्वरितेन अधिकारः, अधिकारसूत्रेषु अपि इदानीं स्वरितचिह्नं न दृश्यते, तद् व्याख्यानेनैव ज्ञायते। आम्, अत्र अस्य अयं स्वरः स्वरितः वर्तते, अतः अस्य अधिकारः ज्ञातव्यः। तद्वद् गणपाठे अपि तत्र अपेक्षितस्वरस्य अपेक्षानुसारेण अपेक्षितस्य स्वरस्य अपेक्षितं स्वरं पुरस्कृत्य तत्र शब्देषु स्वरनिर्देशः क्रियते स्म, एवं खलु? परन्तु इदानीं सा परिपाटी नास्ति, व्याख्यानेन एव सर्वं ज्ञायते। अतः कथयति, एकश्रुत्या वा, नाम उभयोस्थाने एकश्रुतिं विधाय वा अथवा स्वरविनिर्मुक्तं सकृदेव पठेत्। तत्र सः किं कृतवान्, सूत्रकारः एकत्र स्वरं सः स्थापयति, उदात्त, नाम स्वरचिह्नं स्थापयति, उदात्तस्य वा अनुदात्तस्य वा। अपरत्र सः स्वरचिह्नं न स्थापयति, प्रायः उदात्तस्य एव स्वरः भवति, अनुदात्तस्य न भवति इति चिन्तयामि। स्वरितस्य तु उपरि एका रेखा स्थाप्यते।
तर्हि यदि उभयोपि ग्रहणं कर्तव्यं स्यात् तर्हि सः एकमेव पठेत्। तत्र स्वराङ्कनं न कुर्यात् गणपाठे। यद्यपि अत्र भ्रमं मा प्राप्नुवन्तु कृपया, यतः पूर्वमेव स्पष्टीकृतवान् अस्मि, पुनः वदन्नस्मि। तत्र पूर्वं स्वराङ्कनं स्वरचिह्नानि स्थाप्यन्ते स्म अष्टाध्यायीसूत्रेषु अपि गणसूत्रेषु अपि गणशब्देष्वपि। तर्हि एतेषां मते एकस्तान्तः इत्यपरे एतेषां मते नाम यदि अत्र तत्र उभयोः अपि ग्रहणं यदि कर्तव्यम् अभविष्यत् तर्हि स्वरविनिर्मुक्ततया पाठं कुर्यात्, एकवारमेव च पठेत्। तथा न सः कृतवान्। सः तयोः शब्दयोः तु वारद्वयं तत्र पाठः दृश्यमानः वर्तते। अतः तेन ज्ञायते यत् अत्र एकः तकारान्तः वर्तते, अपरश्च अत्र अकारान्तः वर्तते। तदेव अग्रे कथयन् अस्ति, तावता एव द्वयोः अपि लाभात्। नाम तत्र उदात्तस्यापि अनुदात्तस्यापि तत्र एकश्रुतिविधानेन वा अथवा स्वरविनिर्मुक्ततया पाठेन वा तत्र द्वयोः अपि प्राप्तिः भवति स्म। उदात्तस्यापि अनुदात्तस्यापि प्राप्तिः भवति स्म, लाघवमपि भवति स्म। तर्हि एकवारमेव पठति स्म, परन्तु तथा न वारद्वयं यदि अत्र वर्तते तर्हि निश्चयेन अत्र एकः तकारान्तः अस्ति इति मन्तव्यमेव इति केषाञ्चन मतं। तदेव कथयति, तावता एव द्वयोः अपि लाभात् त्वत् त्व समसिम इत्यनुच्चानि इति फिटसूत्राच्च। नाम अत्र अस्मिन् प्रामाण्यान्तरमपि अस्ति भोः। फिटसूत्रमग्रे अस्माभिः पठिष्यते। स्वरप्रकरणादिषु एव अग्रे पठिष्यन्ते। तत्र पश्यन्तु, तस्मिन् सूत्रे त्वत् त्व इति स्पष्टतया विभागः कृतः वर्तते। तत्र त्वत् इति एकः तकारान्तः पठितः वर्तते, त्व इति च अपरः अकारान्तः शब्दः पठितः वर्तते। अतः फिटसूत्रं दृष्ट्वा अपि च पूर्वं याः युक्तयः अत्र उक्ताः, नाम एकश्रुत्या वा स्वरविनिर्मुक्तं वा एकवारमेव पठति स्म अन्यथा। अतः एकवारपठनेनैव उदात्तस्य वा अनुदात्तस्य वा ग्रहणं तत्र भवति स्म, वा न वा? अपि च फिट्सूत्रमपि तत्र प्रमाणं वर्तते। त्वत् त्व सम सिम एते केचन शब्दाः तत्र परिगणिताः। तत्र त्वत् इति तकारान्तः पृथक्, त्व इति अकारान्तः पृथक्। अतः तदपि अत्र प्रमाणं भवति यत् प्रकृते एकः तकारान्तः वर्तते, एकः अकारान्तः वर्तते इति अपरे केचन विद्वांसः कथयन्ति। तर्हि वृत्तिकृतः अपि मतम् उक्तम्। एकः उदात्तः अपरः अनुदात्तः, उभौ अपि अदन्तौ इति वृत्तिकृदादयः कथयन्ति। एषु एकः तकारान्तः वर्तते, अपरः अकारान्तः वर्तते, अन्ये विद्वांसः कथयन्ति इति सर्वेषामपि विदुषां मतं पुरतः उपस्थाप्य अनयोः विषये, अनयोः शब्दयोः विषये मूले उक्तवान् व्याख्याता। ग्रन्थकारः मूले ग्रन्थकारः उक्तवान्, व्याख्याता तस्य व्याख्यानं व्यधायि। सम्यक् अग्रे कथयति, स्तरीरुत्वद्भवति स्तरीः स्तरीरु इति प्रायः पृथकेव शब्दः वा इति। स्तरीरु त्वद्भवति, सूत उ त्वत् इति ऋग्व्याख्यावसरे वेदभाष्ये त्वदिति सर्वादिपठितः अनुदात्तोऽयम् अन्यपर्यायः इत्युक्तत्वात्। एतद् द्रष्टव्यं, नाम ऋग्वेदमन्त्रस्यास्य कदाचित् सायणस्य एव भाष्यस्य विषये चर्चाम् एषः कुर्वन् स्यात्। तदर्थम् एतद् मन्त्रगतं सायणभाष्यम् अपि एकवारम् उद्घाट्य द्रष्टव्यम्। स्तरीरु त्वद्भवति, सूत उ त्वत् इति व्याख्यावसरे, नाम ऋग्वेदस्य व्याख्यावसरवेलायां
वेदभाष्ये नाम कश्चन भाष्यकारः कथयति तत्र किं त्वदिति नाम त्वत् इति शब्दः सर्वादिपठितः नाम सर्वादिगणे पठितः भगवता पाणिनिना अथवा विद्वद्भिः सर्वादिशब्देषु एषः मन्यते। अनुदात्तोऽयं नाम अनुदात्तः अपि एषः वर्तते। अपि च कस्मिन् अर्थे अन्यपर्यायः नाम अन्यपर्यायः अयं भवति इत्युक्तत्वाच्च नाम एवम् इदं तत्र वेदभाष्यकारस्यापि तत्र प्रमाणम् आदाय पोषयन् अस्ति विषयं व्याख्याता नाम तत्र एवं वेदभाष्यकारः अपि एवं कथयति यत् अनयोः द्वयोः शब्दयोः एकः तकारान्तः अपि अस्ति। अत्र वेदभाष्यकारोऽपि प्रमाणभूतः भवति, वैदिकः प्रयोगस्तु अस्ति एव। एवं खलु। अग्रे केचन विचाराः अन्येऽपि सन्ति अत्र त्वत् शब्दविषये। कथयति त्वदाधरमधुरमधूनि पिबन्तम् एवं खलु इति जयदेवप्रयोगाच्च इति जयदेवः श्रीजयदेवः कवि सम्राट् अतीव प्रसिद्धः कविः गीतगोविन्दादीनाम् अतीव रसोपेतानां रसालङ्कारोपेतानां ग्रन्थस्य प्रणेता अभूव कश्चन अतीव प्रसिद्धः जयदेवः। तर्हि तत्र त्वदाधरमधुरमधूनि पिबन्तम् इति जयदेवप्रयोगाच्च नाम सः तथा तत्र प्रयोगं कृतवान्। तत्रापि त्वदाधर इत्यत्र त्वत् इति शब्दः तेन प्रयुक्तः अन्यपर्यायार्थे। तदेव कथयन् अस्ति अग्रे तत्र हि त्वच्छब्दः अन्यपर्यायः इति अन्यपर्याये एव तत्र प्रयुक्तः वर्तते। सम्यक् न तु युष्मत्पर्यायः इत्यर्थः। कथयति त्वतः अधरः इति विग्रहः इति तत्र इति विगृह्यते तत्र। त्वतः तत्र प्रायः षष्ठी, अतः तत्र अन्यस्य अधर इति प्रायः अर्थः तत्र गृहीतः वर्तते। तत्र प्रसङ्गानुसारं तथा ज्ञायते यत् तत्र त्वत् शब्दः एव अन्यपर्यायः प्रयुक्तः वर्तते इति। इतोपि व्याख्यानम् अग्रे करोति अन्यस्याः अधरः इत्यर्थः। तदेव इति स्पष्टतया एव उक्तवान् एषः ग्रन्थकारः नाम अन्यस्याः अधरः न तु तदेव अग्रे तदपि स्पष्टीकरोति न तु तवाधरः इति विवक्षितम्। नाम युष्मच्छब्दे अपि त्वद् इति शब्दः लभ्यते समासे, तत्र अस्ति प्रक्रिया अग्रे। त्वदधरः नाम तव अधरः इत्यपि अर्थः नाम युष्मच्छब्दस्यापि तत्र त्वत् इति रूपलाभः भवति प्रक्रिया निर्वाहः यदा भवति समासे। तव गृहं त्वद्गृहम् इति वदामः खलु वयं, तत्र युष्मच्छब्दः अस्ति। तव पुस्तकं त्वत्पुस्तकम् इति समासे वदामः वयं, तत्र अस्ति प्रक्रिया नाम त्वत् शब्दः युष्मच्छब्दादपि लभ्यते परन्तु प्रकृते युष्मच्छब्दः नास्ति। प्रकृते त्वत् इति शब्दः अन्यपर्यायः एव अस्ति, तत्र प्रसङ्गं दृष्ट्वा ज्ञायते। अतः अन्यस्याः अधरः इत्येव तत्र विवक्षा वर्तते। अतः तत्र त्वत् शब्दः अन्यपर्यायः एव प्रयुक्तः वर्तते। अतएव व्याख्याता कथितवान् न तु तवाधर इति विवक्षितम् इति। अग्रे कथयति पश्यति दिशि दिशि रहसि भवन्तम् इति पूर्ववाक्येन अन्वयानुपपत्तेः इति। नाम पश्यति दिशि दिशि रहसि भवन्तम् इति तत्र गीतगोविन्दे अथवा तत्र अस्य जयदेवस्य काव्ये इतः पूर्वं यदि पश्यति दिशि दिशि रहसि भवन्तम् इति पूर्ववाक्यं यदि पश्यामः तेन वाक्येन सह अन्वयस्य अनुपपत्तिः भवति। अन्यथा यदि अत्र अन्यार्थं त्वत् शब्दस्य न स्वीकुर्मः,
अतः प्रकृतियुष्मदर्थः त्वद् इत्यस्य गृहीतुं न शक्यते। अत्र त्वत् इति तकारान्तः एव शब्दः जयदेवस्य त्वदादहर मधुरमधूनि पिबन्तम् इति प्रयोगे वर्तते, न तु युष्मच्छब्दः अत्र वर्तते। अतः तत्रत्य तस्य काव्यस्य प्रसङ्गं दृष्ट्वा अपि ज्ञायते। एवं खलु? तर्हि सर्वेषामपि सर्वविधानि मतानि अत्र स्थापितवान् ग्रन्थकारः। व्याख्याता तु तत्र इतोपि सूक्ष्मतया अधीत्य अथवा अन्येषां वैदिकानाम् अपि च लौकिकानाम् अपि सर्वेषामपि मतानि अत्र पुरस्कृत्य एकः अत्र तकारान्तः वर्तते इत्येव प्रतिपादितवान् वर्तते। अतः रुचिकरः कश्चन विचारः त्वच्छब्दविषये प्रवृत्तः काव्यस्य उदाहरणं वेदस्य च उदाहरणं पुरस्कृत्य अत्र विविधैः प्रमाणैः तत्र स्पष्टीकरणं कृतं। वस्तुतः वृत्तिकृतः अपि पक्षः तथा नाम अप्रबलः वर्तते इत्यपि वक्तुं न शक्नुमः, यतोहि तेनापि ऋग्वेदस्य उदाहरणद्वयं तत्र प्रदर्शितमेव। तत्र उदात्तत्वम् अनुदात्तत्वम् अपि प्रदर्शितं। सः विषयः भिन्नः। कदाचित् तत्र उदात्तत्वं प्रकारान्तरेण कदाचित् विद्वद्भिः प्रतिपाद्येत, परन्तु इदमित्थन्तया अयं तकारान्तः एव, अथवा अयं नाम अनयोः एकः तकारान्तः अपरः अकारान्तः इत्येव, अथवा उभौ अपि अदन्तौ इत्येव इति एतादृशः विषयः न तु मूलकारेण स्पृष्टः न च व्याख्यात्रा स्पृष्टः। यतः उभयत्रापि पक्षद्वये अपि प्रामाण्यं वर्तते, प्रयोगाः सन्ति। तर्हि एतादृशस्थित्याम् अस्माभिः किं कर्तव्यम्? इदमेव कर्तव्यं, विभिन्नानि मतानि आदाय शब्द साधनाय प्रवर्तनीयम्। वेदे यत्र उदात्तत्वम् अनुदात्तत्वमपि त्व इति शब्दस्य दृश्यते, तदा काशिकाकृतं मतं स्वीकृत्य प्रवर्तनीयम्। यत्र एकः तकारान्तः दृश्यमानः वर्तते वेदे लोके च, तत्र अस्य तकारान्तत्वमपि प्रथमस्य त्व इति शब्दस्य अङ्गीकर्तव्यमेव। यतोहि प्रयोगशरणं व्याकरणं, प्रयोगः यथा वर्तते तस्य अन्वाख्यानाय व्याकरणशास्त्रं निर्मितं वर्तते इति वयं जानीमः। एवं खलु? इति त्व अथवा त्वत् इति शब्दद्वयविषये कश्चन विशेषः अत्र उक्तः। अधुना सर्वादिगणे अग्रिमः शब्दः भवति नेम। तत्र व्याख्याता नेम इत्यर्धे इति मूले पश्यन्तु। मूले तत्र उच्यते किल, नेम इत्यर्धे, अर्धार्थे, अर्धशब्दस्य यः अर्थः भवति तस्मिन् अर्थे अयं नेमशब्दः अपि प्रयुज्यते इत्यर्थः। सर्वनामसंज्ञा तस्य अपेक्षिता इति कृत्वा गणे तस्य निवेशः। व्याख्याता तत्र कथयति वर्तते इति शेषः, नाम नेम इति शब्दः अर्धार्थे वर्तते इति अत्र शेष योजनं कर्तव्यं वाक्ये। वर्तते इति योजनीयम् अर्थः अवगन्तव्यः इत्यर्थः। अग्रे प्रनेमस्मिन् ददृशे सोमो अन्तः इति ऋचि अर्थात् ऋग्वेदे तथा दर्शनादिति भावः। नाम वेदे तथा अर्धार्थे अस्य प्रयोगः कृतः वर्तते ऋग्वेदे। तस्य ऋचमपि यत्र आनीय प्रस्तुतवान् व्याख्याता, प्रनेमस्मिन् ददृशे सोमो अन्तः। नाम ऋचि तथा अस्य अर्थः दृश्यते, अतः अर्धार्थे वाङ्मये नेमशब्दः प्रयुक्तः दृश्यते, अतः अस्य अर्धार्थः ग्राह्यः इति नेमशब्दविषये विशेषः। ततः परं गणे अग्रिमः शब्दः वर्तते सम इति। तत्र कथयति
समः सर्वपर्यायः सम इति व्याख्याता सम इति कथयति मूले पश्यन्तु समः सर्वपर्यायः इति नाम सर्वशब्दस्य यः अर्थः सः एव अर्थः सम इति शब्दस्यापि भवति अर्थभेदो नास्ति कथयति अग्रे सर्वशब्दसमानार्थकः एव समशब्दः सर्वादिगणे पठितः इत्यर्थः समीचीनं पङ्क्तेः अर्थः सरलः एव अत्र किमपि वक्तव्यमिति नास्ति अग्रे कथयति तुल्यपर्यायस्त्विति मूले पश्यन्तु तुल्यपर्यायस्तु नेह गृह्यते नाम समशब्दस्य सर्व इत्येव अर्थः भवति इति नास्ति समशब्दस्य तुल्यः इत्यपि अर्थः भवति त्रिषु लिङ्गेषु एवं खलु तर्हि प्रकृते तुल्यार्थोऽपि स्यात् वा नाम तुल्यार्थे अपि समशब्दस्य सर्वनामसंज्ञा भवति वा इति जिज्ञासा जायते तत्र सिद्धान्तः क्रियते नैव सर्वादिगणे पठितः समशब्दः सर्वपर्यायः नाम सर्वार्थकः एव वर्तते नाम सर्व इत्यस्य यः अर्थः तस्मिन् अर्थे एव प्रयुज्यते न तु तुल्यार्थे अपि प्रयुज्यते कुतः तत्र प्रमाणं किं तत्र व्याख्याता कथयति ज्ञापकादिति मूले पश्यन्तु यथासङ्ख्यमनुदेशः समानाम् इति ज्ञापकात् यथासङ्ख्यमनुदेशः समानाम् इति सूत्रम् अस्माभिः पूर्वं पठितं वर्तते यवलपरे यवलावा इति वार्तिकपठनसन्दर्भे एवं खलु अतः तेन तत्र समशब्दः तुल्यपर्यायः समसम्बन्धी विधिः तत्र यथासङ्ख्यं बोध्यः इति खलु उच्यते तर्हि तत्र समशब्दः तुल्यार्थः वर्तते यदि तुल्यार्थः अपि समशब्दः सर्वनामसंज्ञकः स्यात् तर्हि समानाम् इति न एतस्य समानाम् इति प्रयोगं न कुर्यात् सूत्रकारः तर्हि सः तत्र सर्वनामकार्यं विधाय पाठं कुर्यात् सूत्रे सम इति शब्दप्रयोगवेलायां तर्हि यथासङ्ख्यमनुदेशः समानाम् इति न वदेत् परन्तु यथासङ्ख्यमनुदेशः समेषाम् इति वदेत् तदेव व्याख्याता कथयन् अस्ति पश्यन्तु अन्यथा तत्र समेषाम् इति निर्दिशेत् इति भावः नाम तत्र समानाम् इति न वदेत् समेषाम् इति वदेत् यतः समशब्दस्य यदि सर्वनामसंज्ञा तुल्यार्थे अपि स्यात् तर्हि ततः समशब्दात् परतः आम् इत्यस्य आमि सर्वनाम्नः सुट् इत्यनेन सुडागमः स्यात् वा न वा सुडागमे सति सम स आम् समसां पुनः बहुवचनजल्यदिनेन एत्वे सति समे सां पुनः षत्वे सति समेषाम् इति रूपं स्यात् परन्तु तथा सूत्रकारेण तत्र न निर्दिष्टं वर्तते सूत्रकारेण तु तत्र समानाम् इत्येव प्रयोगः कृतः वर्तते सम्यक् अतः समशब्दः सर्वनामसंज्ञां तदा एव भजते यदा तस्य सर्वः इति अर्थः भवति अथवा सर्वशब्दस्य यः अर्थः स एव अर्थः यदा तस्मिन्नेव अर्थे यदा अयं शब्दः प्रयुज्यते तुल्यार्थे तु अस्य सर्वनामसंज्ञा न भवति इति अस्माभिः तत्र स्पष्टतया बुद्धौ स्थापनीयः विषयः समीचीनम् अग्रे व्याख्यात्रा कश्चन विशेषः उच्यमानः वर्तते पश्यन्तु गणे इदानीं तत्र समशब्दं यावत् विचारः जातः वर्तते
एवमेव सीम इति शब्दः अपि वर्तते। एवं खलु? सीमः कृत्सने च शक्ते च स्यान्मर्यादा अवबद्धयोः इति तत्र तत्त्वबोधिन्यां सीमशब्दस्यापि अर्थः उक्तः वर्तते। यद्यपि मूले सीमशब्दस्य अर्थः न दृश्यते, एतावता तु सीमशब्दस्य अर्थः न चर्चितः। व्याख्यात्रापि एतावता तस्य अर्थः न चर्चितः, प्रायः साक्षात् अग्रे एव प्रविष्टः व्याख्याता अपि अविशेषात् न चर्चितः स्यात्। तत्त्वबोधिनिकारः कथयति पश्यन्तु। सीमः कृत्सने, कृत्सनः नाम तदेव सर्वशब्दस्य यः अर्थः तस्मिन् अर्थे अपि सीमशब्दः प्रयुज्यते। शक्ते च, शक्तार्थे अपि प्रयुज्यते। शक्ते च स्यान् मर्यादा अवबद्धयोः, मर्यादार्थे अपि वर्तते, अवबद्धार्थे अपि सीमशब्दः वर्तते। अतः अत्र विशेषः नोक्तः इति कृत्वा तर्हि सर्वस्मिन्नपि अर्थे सीमशब्दस्य तत्र सर्वनामसंज्ञा अस्माभिः ज्ञातव्या, तावदेव। अग्रे तत्र विशेषः वक्ष्यते, अन्तरशब्दविषये विशेषः वक्ष्यते, तद्वयम् अग्रिमे पाठे ज्ञास्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते, अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य द्वितीयः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे एषः 34 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।